खिलशास्त्रसुधा जलते महितोपनिषत्कधिकार्तनिधे हृदये कलये विमलं चरणं भवशङ्करदेशिगमे शरणं करुणावरुणालयपालय मां भवसागरदुःखविदून रजिताखिलदर्शनतत्त्वविदम्

मम पारयमोहमहाजलधिं भवशङ्गरदेशिकमे शरणं सुकृतेत्यघृदे बहुधा भवतो भविदासमदर्शनलालसता अधिदीनमिमं परिपालय मां भवशङ्गरदेशिकमे शरणं जगतीमवितुं कलिताकृतयो कृतयो विचरन्दि अहिमांशुरिवात्र विभासि पुरो भवशङ्गरदेशिकमे शरणं गुरुपुङ्गवङ्गवकेतन ते समदामयतां न हि कोऽपि सुधिं शरणागदवत्सलतत्वनिधे भवशङ्गरदेशिकमे शरणं विदितानमया विशदैककला न च किञ्चनकाञ्जिनमस्ति गुरो द्रुतमेव विदेहि कृपां सहजां भवशङ्करदेशिकमे शङ्गरदेशि गमे शरणं भवशङ्करदेशिकमे शरणं भव शरणम्